देवं विजितधनुजं सूत्रवत्या समेतम् ॐ भूः विश्वक्षेणमावाहयामि ॐ भुवः विश्वक्षेणमावाहयामि ॐ सुवः विश्वक्सेनमावाहयामि ॐ भूर्भुवः स्वः विश्वक्षेणमावाहयामि स्थापयामि पूजयामि ओम सपरवाराय श्रीमते विश्वक्षेणाय नमः। आदयोः आद्यं समर्पयामि त्रीणि पदाविचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् श्रीमते विश्वक्सेनाय नमः। हस्तयोः अर्घ्यं समर्पयामि वादे वादे भगवादिनो नो धनेषु विप्रामृतारतज्ञाः अस्मदप्यपरमालयत्वं कृत्तायादिपतिभिर्देवजानैः श्रीमते विश्वक्सेनाय नमः। हस्तयोः आचमनीयं समर्पयामि आपोहिष्टामयोपवस्थानोर्धे दधातनः మహేరణాయ చక్షసే మిగిచ్చిన తమలపాకుతో యోగశివతమూర్త నిదానంగా నీళ్లు ప్రోక్షణ చేస్తుండండి. ఓం ఆపోష్టామయోభవస్థానవోర్జేదదాతన మహేరణాయ చక్షసే యోగశివతమూర్తస్తస్య భాగే దేవనః ఉషదీరవ మాతరః స్వాదరంగమామ